श्रीगुरुभ्यो नमः। वन्दे वेदान्तदेशिकं। श्रीवेदान्तदेशिकवर्याः महान् तार्किकः, स्वयं कविश्चायम्। अत एव कवितार्किककेसरी इति सार्थकबिरुदाङ्कितः। अस्य कविवरस्य स्तोत्रग्रन्थाः लोके अत्यन्तं सुप्रसिद्धाः। तेषां सुदर्शनाष्टकमिति स्तोत्रम् अतीव लोकप्रियम्। विशेषतः विद्यार्थिजनाः बहवो अस्य स्तोत्रस्य कण्ठस्थीकरणं कुर्वन्ति। परीक्षाकालेषु बहुधा अनुसन्धानं कुर्वन्ति च। यद्यपि यथा मातुः स्तन्यं तत्प्रभावज्ञानरहितस्य शिशोः अपि रक्षणं करोति, तद्वत् स्तोत्रपठनस्य अनुसन्धानस्य फलं तु यद्यपि लभ्यते, तथापि स्तोत्रस्य अस्य शब्दार्थसहिततया श्लोकस्थ विषयज्ञानं प्राप्नुमः तदा तत्पठनकाले तस्य रसास्वादं श्लोकानुसन्धानावसरे श्रद्धां च वयं प्राप्नुमः इति अत्र उद्देश्यः। तदन्तर्गततया श्रीवेदान्तदेशिकवर्याणां श्रीसुदर्शनाष्टकमिति स्तोत्रग्रन्थस्य श्लोकशः पद्यशः तद्गतार्थान् विज्ञाय कवेः श्रीवेदान्तदेशिकवर्यस्य कवनसुरभिम् आस्वादयामो वयं। ततः पूर्वं काचित् भूमिका। कदाचित् श्रीवेदान्तदेशिकवर्यः श्रीभीन्द्रपुरक्षेत्रे न्यवसदिति तदानीन्तनकाले लोकप्रसिद्धानि नैकानि कुत्सितानि मतानि खण्डयन् परमतभङ्गमिति ग्रन्थरचनां कर्तुं सङ्कल्प्य सा रचना प्रतिवादिजनानां पराजयमुद्दिश्य स्वमतोपस्थापनाय सर्वजनप्रदं भगवदायुधेषु अग्रगण्यं सर्वोपास्यं प्रसादप्रवरं श्रीसुदर्शनं प्रार्थयामास इति। अष्टश्लोकात्मिका फलश्रुत्या नवश्लोकसमन्वितेयं स्तुतिः। अपि च अत्र प्रत्येकं श्लोकेन एकमायुधं विशेषतया स्तौति कविः। एवम् अष्टभिः श्लोकैः भगवतः अष्टायुधानि स्तुतानि इव। श्लोकस्य विश्लेषणावसरे तस्यापि उल्लेखः क्रियते। तदधुना प्रथमश्लोकं पश्यामो वयम्। प्रतिभटश्रेणिभीषणः वरगुणस्तोमभूषणा जनिभयस्थानतारणः जगदवस्थानकारणा निखिलदुष्कर्मकर्षणा निगमसद्धर्मदर्शना जय जय श्रीसुदर्शना जय जय श्रीसुदर्शना। प्रथमश्लोकेन शङ्खायुधं प्रस्तावितम्। अष्टसु श्लोकेष्वपि अन्तिमपादं समानं जय जय श्रीसुदर्शन जय जय श्रीसुदर्शन इति। हे सुदर्शन, त्वं सर्वोत्कर्षेण वर्तस्व इत्यर्थः। पदविभागं पश्यामः। प्रतिभटश्रेणिभीषण वरगुणस्तोमभूषण जनिभयस्थानतारण जगदवस्थानकारण निखिलदुष्कर्मकर्षण निगमसद्धर्मदर्शन। इमे षड् शब्दाः अपि श्रीसुदर्शनं सम्बोधयितुं प्रयुक्ताः। अतः सम्बोधनप्रथमा विभक्तौ वर्तन्ते। प्रतिपदार्थान् जानीमो वयम्। प्रतिभटश्रेणी अर्थात् प्रतिकूलाः शत्रवः, तेषां श्रेणिः समूहः, तत्समूहं प्रति भीषण, भीषणशब्दस्य भयङ्करः भयावहः इत्यर्थः। एवञ्च वराणां गुणानां स्तोम, वरगुणस्तोम इति। वरः नाम उत्तमः श्रेष्ठः इति भावः। गुणाः ज्ञानादिसद्गुणाः, भूषण आभरणं यस्य। अत्र उभयथापि अर्थः
ग्रहीतुं शक्नुमः। उत्तमगुणा एव आभरणानि यस्य इति एको अर्थः। वरगुणस्तोमः साक्षात् भगवान्। वराणां गुणानां समूहः यस्य स भगवान् तस्य भूषण इति अपरः अर्थः। जनिभयस्थानतारण जन्मप्राप्तिस्थानान् अर्थात् विविधयोनिषु पापपुण्यानाम् अनुभवाय यत् जन्म प्राप्नोति पुरुषः तस्मात् कारणात् संसारसागरं तारयति योऽयं जगदवस्थानकारण जगतः उपस्थितेः कारणं यत्तत् तस्य सम्बुद्धिः निखिलदुष्कर्मकर्षण निखिलानां समस्तानां दुष्कर्मणां दुरितानां पापकर्मणां कर्षयति इत्युक्तौ हिंसयति हिंसनम् इत्यर्थः। निगमसद्धर्मदर्शन निगमशब्दस्य वेदः इत्यर्थः। सद्धर्मस्य श्रेष्ठधर्मस्य दर्शनप्रदर्शक। एवमाहत्य षट्पदैः सुदर्शनं संस्तुत्य अन्ते तव जयोस्तु इति आकाङ्क्षयति कविः। तात्पर्यं तावत् प्रतिभटान् प्रति शत्रून् प्रति तत्सङ्गं प्रति भीषणभयानकः योऽयं तस्य सम्बुद्धिः सम्बोधनं श्रेष्ठगुणानां समूह एव यस्य भूषणम्। तादृश अत्र गुणशब्दस्य ज्ञानबलैश्वर्यादि निखलकल्याणगुणाः यदि गृह्यते तदा वरगुणस्तोमः साक्षात् भगवान् भवति। तस्य भूषण तस्य अलङ्कारभूत इत्यर्थः। जन्मप्राप्तिस्थानान् अर्थात् विविधयोनिषु पापपुण्यानाम् अनुभवाय यत् जन्म प्राप्नोति पुरुषः तस्मात् कारणात् संसारसागरं तारयति योऽयं जगतः उपस्थितेः कारणं यत्तत् तस्य सम्बुद्धिः निखिलानां दुरितानाम् अर्थात् पापानाम् अपहर्ता योऽयं स्वयं। तादृश हे सुदर्शन निगमेषु वेदेषु यः सद्धर्मः तस्य प्रदर्शक अर्थात् धर्ममार्गप्रदर्शक इति भावः अत्र। इति एतादृशगुणसमन्वित हे सुदर्शन जय विजयी भव इति अस्य श्लोकस्य सारः। निगमान्तमहादेशिकाय नमः। श्री सुदर्शनाष्टकम्। श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। प्रतिभटश्रेणिभीषण वरगुणस्तोमभूषण जनिभयस्थानतारण जगदवस्थानकारण निखिलदुष्कर्मकर्षण निगमसद्धर्मदर्शन जय जय श्री सुदर्शन जय जय श्री सुदर्शन। प्रतिभटश्रेणिभीषण वरगुणस्तोमभूषण जनिभयस्थानतारण जगदवस्थानकारण निखिलदुष्कर्मकर्षण निगमसद्धर्मदर्शन जय जय श्री सुदर्शन जय जय श्री सुदर्शन।